गीतामृतं। महाभारतयुद्धे अर्जुनः मोहग्रस्तः अभवत्। तदा श्रीकृष्णः अर्जुनाय उपदेशं दत्तवान्। सः उपदेशः भगवद्गीता इति प्रसिद्धः अस्ति। आहारः त्रिविधः भवति: सात्विकः, राजसः, तामसः च। सात्विकः आहारः आयुः, बलम्, आरोग्यं च वर्धयति। राजसः आहारः दुःखं, रोगं च जनयति। तामसः आहारः आलस्यं, जडतां च वर्धयति। दानमपि त्रिविधम् अस्ति: सात्विकं, राजसं, तामसं। सात्विकं दानं योग्यकाले योग्यपात्रे च दीयते। राजसं दानं फलस्य आशया दीयते। तामसं दानम् अनादरेण अयोग्यपात्रे दीयते। तपः त्रिविधम् अस्ति: शारीरं, वाङ्मयं, मानसं। शारीरं तपः शौचम्, अहिंसा, गुरुसेवा च। वाङ्मयं तपः सत्यं, प्रियं, हितं वचनं। मानसं तपः मनःप्रसादः, आत्मनिग्रहः च। नीति: यथा आहारः तथा विचारः। सात्विकता जीवनस्य आधारः।